विशालकरुणं विभुं तरुणचन्द्रसद्भूषणं धराधरसुतापतिं तरुणचन्द्रकोटिप्रभं मनोरथविवर्धनं दुरितवर्गविध्वंसनं महाबलशिवं भजे महितसर्वकल्याणदम् समाहितमानोनुतं शमितदैत्यदम्भं प्रभं भवार्णवविशोषणं विहितभक्तसन्तोषणं चराचरसुगन्धिरं विद्युतपालचन्द्रं शिवं नमामि गिरिजापतिं नलिननेत्रमित्रं परम् पराभवविवर्जितं जय जयेति देवयनुतं नमामि जगतां गुरुं जननमृत्युदूरं हरम् जनार्दन सहोदरी नयन पद्मभानुपमम् पुराणपुरुषार्चितं शरणलोकसंरक्षकम् दुराचरणभीषणं दुरितवर्गसंहारिणं महागिरिवराश्रयं मुनिवरेण्यसंसेवितं हिरण्यनिधिदायकं करुणयैव संरक्षकम् कलाकरसुशेखरं नमत नित्यकल्याणदम् महागदविदारणं मदनगर्वविश्लोषणं भवं त्रिपुरघातिनं यनलनेत्रमिन्द्रार्चितं गिरीन्द्रतनयासकं सकलसौख्यसन्दायकम् महाबलमुपास्महे निगमगम्यरूपं शिवम् शिलीन्द्रकुसुमप्रियं वरशिरीशमाल्यान्वितं सुबिल्वदलपूजितं वनजदिव्यपुष्पप्रियं विरिञ्चि हरिसन्नुतं भजत पञ्चवक्त्रं प्रभुं प्रपञ्चपरिपालकं वरचिरन्तनाभ्यर्चितम् मनोरथविदायकं मनुकुलेश सम्पूजितं ह्युमार्थसुकलेवरं विद्युतदिव्यगङ्गापगम् वृषेन्द्रवरवाहनं सुरवरेन्द्रसन्तोषणं जगद्भरणमीश्वरं तरुणचन्द्रमौलिं भजे विशालकरुणं विभुं तरुणचन्द्रसद्भूषणं धराधरसुतापतिं तरुणचन्द्रकोटिप्रभं मनोरथविवर्धनं दुरितवर्गविध्वंसनं महाबलशिवं भजे महितसर्वकल्याणदम् समाहितमानोनुतं शमितदैत्यदम्भं प्रभं भवार्णवविशोषणं विहितभक्तसन्तोषणं चराचरसुगन्धिरं विद्युतपालचन्द्रं शिवं नमामि गिरिजापतिं नलिननेत्रमित्रं परम् पराभवविवर्जितं जय जयेति देवयनुतं नमामि जगतां गुरुं जननमृत्युदूरं हरम् जनार्दन सहोदरी नयन पद्मभानुपमम् पुराणपुरुषार्चितं शरणलोकसंरक्षकम् दुराचरणभीषणं दुरितवर्गसंहारिणं महागिरिवराश्रयं मुनिवरेण्यसंसेवितं हिरण्यनिधिदायकं करुणयैव संरक्षकम् कलाकरसुशेखरं नमत नित्यकल्याणदम् महागदविदारणं मदनगर्वविश्लोषणं भवं त्रिपुरघातिनं यनलनेत्रमिन्द्रार्चितं गिरीन्द्रतनयासकं सकलसौख्यसन्दायकम् महाबलमुपास्महे निगमगम्यरूपं शिवम् शिलीन्द्रकुसुमप्रियं वरशिरीशमाल्यान्वितं सुबिल्वदलपूजितं वनजदिव्यपुष्पप्रियं विरिञ्चि हरिसन्नुतं भजत पञ्चवक्त्रं प्रभुं प्रपञ्चपरिपालकं वरचिरन्तनाभ्यर्चितम् मनोरथविदायकं मनुकुलेश सम्पूजितं ह्युमार्थसुकलेवरं विद्युतदिव्यगङ्गापगम् वृषेन्द्रवरवाहनं सुरवरेन्द्रसन्तोषणं जगद्भरणमीश्वरं तरुणचन्द्रमौलिं भजे विशालकरुणं विभुं तरुणचन्द्रसद्भूषणं धराधरसुतापतिं तरुणचन्द्रकोटिप्रभं
मनोरथविवर्धनं दुरितवर्गविध्वंसनम् महाबलशिवं भजे महितसर्वकल्याणदम् समाहितमानोनुतं शमितदैत्यदम्भं प्रभं भवार्णवविशोषणं विहितभक्तसन्तोषणम् चराचरसुगन्धिरं विद्युतपालचन्द्रं शिवम् नमामि गिरिजापतिं नलिननेत्रमित्रं परम् पराभवविवर्जितं जय जयेति देवयनुतं नमामि जगतां गुरुं जननमृत्युदूरं हरम् जनार्दन सहोदरी नयन पद्मभानुपमम् पुराणपुरुषार्चितं शरणलोकसंरक्षकम् दुराचरणभीषणम् दुरितवर्गसंहारिणम् महागिरिवराश्रयं मुनिवरेण्यसंसेवितम् हिरण्यनिधिदायकं करुणयैव संरक्षकम् कलाकरसुशेखरं नमत नित्यकल्याणदम् महागदविदारणं मदनगर्वविश्लोषणम् भवं त्रिपुरघातिनं ह्यनलनेत्रमिन्द्रार्चितम् गिरीन्द्रतनयासकं सकलसौख्यसन्दायकम् महाबलमुपास्महे निगमगम्यरूपं शिवम् शिलीन्द्रकुसुमप्रियं वरशिरीशमाल्यान्वितं सुबिल्वदलपूजितं वनजदिव्यपुष्पप्रियम् विरिञ्चि हरिसन्नुतं भजत पञ्चवक्त्रं प्रभुम् प्रपञ्चपरिपालकं वरचिरन्तनाभ्यर्चितम् मनोरथविदायकम् अनुकुलेशसम्पूजितम् ह्युमार्थसुकलेवरं विद्युतदिव्यगङ्गापगम् वृषेन्द्रवरवाहनं सुरवरेन्द्रसन्तोषणम् जगद्भरणमीश्वरं तरुणचन्द्रमौलिं भजे विशालकरुणं विभुं तरुणचन्द्रसद्भूषणम् धराधरसुतापतिं तरुणचन्द्रकोटिप्रभम् मनोरथविवर्धनं दुरितवर्गविध्वंसनम् महाबलशिवं भजे महितसर्वकल्याणदम् समाहितमानोनुतं शमितदैत्यदम्भं प्रभं भवार्णवविशोषणं विहितभक्तसन्तोषणम् चराचरसुगन्धिरं विद्युतपालचन्द्रं शिवम् नमामि गिरिजापतिं नलिननेत्रमित्रं परम् पराभवविवर्जितं जय जयेति देवयनुतं नमामि जगतां गुरुं जननमृत्युदूरं हरम् जनार्दन सहोदरी नयन पद्मभानुपमम् पुराणपुरुषार्चितं शरणलोकसंरक्षकम् दुराचरणभीषणम् दुरितवर्गसंहारिणम् महागिरिवराश्रयं मुनिवरेण्यसंसेवितम् हिरण्यनिधिदायकं करुणयैव संरक्षकम् कलाकरसुशेखरं नमत नित्यकल्याणदम् महागदविदारणं मदनगर्वविश्लोषणम् भवं त्रिपुरघातिनं ह्यनलनेत्रमिन्द्रार्चितम् गिरीन्द्रतनयासकं सकलसौख्यसन्दायकम् महाबलमुपास्महे निगमगम्यरूपं शिवम् शिलीन्द्रकुसुमप्रियं वरशिरीशमाल्यान्वितं सुबिल्वदलपूजितं वनजदिव्यपुष्पप्रियम् विरिञ्चि हरिसन्नुतं भजत पञ्चवक्त्रं प्रभुम् प्रपञ्चपरिपालकं वरचिरन्तनाभ्यर्चितम् मनोरथविदायकम् अनुकुलेशसम्पूजितम् ह्युमार्थसुकलेवरं विद्युतदिव्यगङ्गापगम् वृषेन्द्रवरवाहनं सुरवरेन्द्रसन्तोषणम् जगद्भरणमीश्वरं तरुणचन्द्रमौलिं भजे विशालकरुणं विभुं तरुणचन्द्रसद्भूषणम् धराधरसुतापतिं तरुणचन्द्रकोटिप्रभम् मनोरथविवर्धनं दुरितवर्गविध्वंसनम् महाबलशिवं भजे महितसर्वकल्याणदम्
समाहितमानोनुतं शमितदैत्यदम्भं प्रभं भवार्णवविशोषणं विहितभक्तसन्तोषणम् चराचरसुमन्दिरं विद्युतपालचन्द्रं शिवम् नमामि गिरिजापतिं नलिननेत्रमित्रं परम् पराभवविवर्जितं जय जयेति देवयनुतं नमामि जगतां गुरुं जननमृत्युदूरं हरम् जनार्दन सहोदरी नयन पद्मभानुपमम् पुराणपुरुषार्चितं शरणलोकसंरक्षकम् दुराचरणभीषणं दुरितवर्गसंहारिणम् महागिरिवराश्रयं मुनिवरेण्यसंसेवितम् हिरण्यनिधिदायकं करुणयैव संरक्षकम् कलाकरसुशेखरं नमत नित्यकल्याणदम् महागदविदारणं मदनगर्वविश्लोषणम् भवं त्रिपुरघातिनं यनलनेत्रमिन्द्रार्चितम् गिरीन्द्रतनयासकं सकलसौख्यसन्दायकम् महाबलमुपास्महे निगमगम्यरूपं शिवम् शिलीन्द्रकुसुमप्रियं वरशिरीशमाल्यान्वितं सुबिल्वदलपूजितं वनज दिव्यपुष्पप्रियम् विरिञ्चि हरिसंनुतं भजत पञ्चवक्त्रं प्रभुम् प्रपञ्चपरिपालकं वरचिरन्तनाभ्यर्चितम् मनोरथविनायकम् अनुकुलेश सम्पूजितम् युमार्थसुकलेवरं विद्युतदिव्यगङ्गापगम् वृषेन्द्रवरवाहनं सुरवरेन्द्रसन्तोषणम् जगद्भरणमीश्वरं तरुणचन्द्रमौलिं भजे विशालकरुणं विभुं तरुणचन्द्रसद्भूषणम् धराधरसुतापतिं तरुणचन्द्रकोटिप्रभम् मनोरथविवर्धनं दुरितवर्गविध्वंसनम् महाबलशिवं भजे महितसर्वकल्याणदम् समाहितमानोनुतं शमितदैत्यदम्भं प्रभं भवार्णवविशोषणं विहितभक्तसन्तोषणम् चराचरसुमन्दिरं विद्युतपालचन्द्रं शिवम् नमामि गिरिजापतिं नलिननेत्रमित्रं परम् पराभवविवर्जितं जय जयेति देवयनुतं नमामि जगतां गुरुं जननमृत्युदूरं हरम् जनार्दन सहोदरी नयन पद्मभानुपमम् पुराणपुरुषार्चितं शरणलोकसंरक्षकम् दुराचरणभीषणं दुरितवर्गसंहारिणम् महागिरिवराश्रयं मुनिवरेण्यसंसेवितम् हिरण्यनिधिदायकं करुणयैव संरक्षकम् कलाकरसुशेखरं नमत नित्यकल्याणदम् महागदविदारणं मदनगर्वविश्लोषणम् भवं त्रिपुरघातिनं यनलनेत्रमिन्द्रार्चितम् गिरीन्द्रतनयासकं सकलसौख्यसन्दायकम् महाबलमुपास्महे निगमगम्यरूपं शिवम् शिलीन्द्रकुसुमप्रियं वरशिरीशमाल्यान्वितं सुबिल्वदलपूजितं वनज दिव्यपुष्पप्रियम् विरिञ्चि हरिसंनुतं भजत पञ्चवक्त्रं प्रभुम् प्रपञ्चपरिपालकं वरचिरन्तनाभ्यर्चितम् मनोरथविनायकम् अनुकुलेश सम्पूजितम् युमार्थसुकलेवरं विद्युतदिव्यगङ्गापगम् वृषेन्द्रवरवाहनं सुरवरेन्द्रसन्तोषणम् जगद्भरणमीश्वरं तरुणचन्द्रमौलिं भजे विशालकरुणं विभुं तरुणचन्द्रसद्भूषणम् धराधरसुतापतिं तरुणचन्द्रकोटिप्रभम् मनोरथविवर्धनं दुरितवर्गविध्वंसनम् महाबलशिवं भजे महितसर्वकल्याणदम् समाहितमानोनुतं शमितदैत्यदम्भं प्रभं भवार्णवविशोषणं विहितभक्तसन्तोषणम्
चराचर सुगन्धिरं विद्युतपालचन्द्रं शिवम् नमामि गिरिजापतिं नलिननेत्रमित्रं परम् पराभव विवर्जितं जय जयेति देवयनुतं नमामि जगतां गुरुं जनन मृत्युदूरं हरम् जनार्दन सहोदरी नयन पद्मभानुपमम् पुराण पुरुषार्चितं शरणलोक संरक्षकम् दुराचरण भीषणं दुरित वर्ग संहारिणं महागिरिवराश्रयं मुनिवरेण्य संसेवितम् हिरण्यनिधिदायकं करुणयैव संरक्षकम् कलाकर सुशेखरं नमत नित्य कल्याणदम् महागद विधारणं मदन गर्व विश्लोषणम् भवं त्रिपुरघातिनं यनलनेत्रमिन्द्रार्चितम् गिरीन्द्रतनयासकं सकल सौख्य संदायकम् महाबलमुपास्महे निगमगम्य रूपं शिवम् शिलीन्द्रकुसुमप्रियं वरशिरीशमाल्यान्वितं सुबिल्वदलपूजितं वनज दिव्यपुष्पप्रियम् विरिञ्चि हरिसन्नुतं भजत पञ्चवक्त्रं प्रभुम् प्रपञ्च परिपालकं वरचिरन्तनाभ्यर्चितम् मनोरथ विधायकम् अनुकुलेश सम्पूजितम् युमार्थ सुखदेवरं विधृत दिव्य गंगापगम् वृषेन्द्रवरवाहनं सुरवरेन्द्र सन्तोषणम् जगद्भरणमीश्वरं तरुणचन्द्रमौलिं भजे।